ब्रह्माण्डेश्वरमहादेवाय नमः तम्भकं यजामहे सुगन्धिं मृत्युवर्धनं वा पूर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमां महादेव मृत्युञ्जय महादेवहिमां शरणागतं जन्ममृत्युजरा व्याधि पीडितं कर्मवन्दनैः सौराष्ट्रे सोमनाथञ्च श्रीशैले मल्लिकार्जुनम् उज्जैन्यं महाकालम् ओङ्कारं ममलेश्वरं परल्यां वैजनाथं च डाकिन्यां भीमशङ्करं सेतुबन्धेतु रामेशं नागेशं दारुकावने वाराणस्यात् विश्वेशं द्रम्भकं गौतमीतटे हिमालये तु केदारं दूषणेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः प्रातपठेन्दर सप्तजन्म कृतं पापं स्मरणे न विनश्यति असितिगिरिसंसात् गज्जलं सिन्धुपात्री सुरतरुरशाखालेखनि लिखति यदि गृहीत्वा शारदा सर्वकालं तद्यपि तव गुणानाम् ईशपारं न याति ॐ ब्रह्मणेश्वराय नमः महादेवाय नमः हर हर महादेव